Namah Paramatmane, Vishwani Deva Savitar Durtani Parasuva, Yad Bhadrandana Asuva. Mama Vishayaha Bhavati Shabda Brahmanoho Ekatvanu Bhave Yoga Shastrasya Upayogitvam Iti. The oneness in word and God. Shabdaha Yaha Asmabhi Vyavrhiyamanaha Bhavati Mukhena Uchariyamanaha Bhavati Saha Apicha Ishvaraha Yaha Vartate Brahma Yad Vartate Tayoho Madhe Ekatvasya Anubhavaha Yaha Vartate Sacha Sadhaka Gocharaha Yaha Anubhavaha Vartate Tam Anubhavam Kartum Yoga Shastram Katham Upakaroti Iti Vishayamadaya Atra Laghavena Prastavami Tat Eyam Sarataya Prastavami Tatra Shabdaha Brahmatvena Vyavahariyate Vayakaranaihi Paranto Shabdasya Ka Kotihi Brahmatvena Vyavahariyate Iti Chetu Dhvanirupaha Yaha Shabdaha Mukhat Shruyamanaha Asti Vaikrityam Avapya Kim Tadbrahmatvam Bhajateva Athava Tasya Utpadakaha Kashchana Anyaha Athava Anyat Kinchana Tasya Utpadakam Tattvam Yadvartate Tadva Iti Chetu Tatra Chaturdha Vak Asmatsu Parikalpyate Asmabhi Parikalpyate Tatra Vachaha Chaturvidhyam Yadvartate Tadvayam jani mahaeva, yatha para pashyanti madhyama vaikari iti, chaturdha vibhachyate. Tatra sharire api tasyaha chaturvidhayaha vachaha sthana vibhagaha krtaha vartate. Yatha tatra paravak bhavati mooladharastha pavana sanskari bhuta mooladharastha shabda brahmarupa spanda shunya bindurupini cha paravagityuchyate iti. Vakyapadiya adinaan granthanam, ambakartriyakhya adinaan cha granthanam, vyakhya bhutanam api sarapurvakam tatra vayam ansham manjusha granthe drashtum shaknumaha, tatra nageshen api evam chaturthshu sthaleshu vachaha vibhagaha krtaha vartate. Samanyaha yaha shabdaha vartate, mukhena asmabhi ucharyamanaha vartate, tasyetu saralataya asmakam anubhavaha jayate. Apicha Kinchit saha kanthadeshat athva hriddeshat urdhum prati ayati ityapi anubhavam vayam kurmaha. Parantu itopi antaha yaha sphotakhyaha antaraha shabdaha vartate tasya krite kathayati shabda brahma rupa spanda shunya sa vak vartate. Nama kinchana chetana tattvameva asmatsu yad vartate. यह परमात्मना अंशभूता वर्तते कस्यांचित स्थितौ परमात्मना सह एकीकारम अवाप्य तत्र शब्दरूपम अभेदम अपि प्राप्नोति अद्वैतत्वं प्राप्नोति अतः तादृशम अद्वैतत्वं पुरस्कृत्य एव वैयाकरणैः उच्यते शब्द ब्रह्म अनादिनिधिं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति उच्यते दार्शनिकैः व्याकरण दार्शनिकैः तत्र वैयाकरणैः अस्य शब्द ब्रह्मणः अनुभवाय यद्यपि शास्त्रोक्तः विषयः एकः अस्ति शास्त्रं पठामः विधानं सर्वविधमपि पठामः परन्तु इतोपि तस्य प्रायोगिकपक्षे अस्माभिः कथम् अनुभवः कर्तुं शक्यते इति चेत् तत्र योगशास्त्रस्य यदि किञ्चित् अस्माभिः अनुसरणं क्रियते आलम्बनं क्रियते योगदर्शनस्य विशिष्य तर्हि वयम् अनयोः मध्ये एकत्वस्य अनुभवं कृत्वा इतोपि स्फुटतया एतस्य विषयस्य अनुभवं कर्तुं शक्नुमः यत् शब्दः कथं ब्रह्म भवति अथवा शब्द एव कथं ब्रह्म अस्ति इति तत्र शरीरे यथा मया चतुर्धा तत्र उक्ताः एव विभागाः तत्र सर्वस्मात् अधः यद् अस्ति भवन्तः तत्र द्रष्टुं शक्नुवन्ति मूलाधारस्थः शब्दब्रह्म मूलाधारस्थः शब्दब्रह्मरूपा परावाग् भवति तस्य एव संस्थानस्य अथवा तस्य एव स्थल विशेषस्य केनचित् नाद विशेषेण यदि आन्दोलनं कृतं भवति तदा तद् तन्नाद विशेषं स्पंद विशेषं च अनुभूयमानः साधकः इतोपि तत्र शब्दस्य उत्पत्तेः आरभ्य तस्य परिचयं यावत् सः तत्र अवगमनं कृत्वा कथं ब्रह्मणः सह सायुज्यं भवति इति अनुभवं कर्तुं शक्नोति
तत्र उक्तमपि यत् नादैः आहित बीजायाम् अन्त्येन ध्वनिना सह आवृत्त परिपाकायां बुद्धौ शब्दः अवधार्यते. नाम शब्दः यदि बुद्धौ अवधारणीयः, सम्यक्तया तस्य स्वरूपं यदि ज्ञातव्यं तर्हि नादविशेषस्य तत्र आलम्बनं स्वीकर्तव्यं वर्तते. तदर्थं तत्र योगाभ्यासस्य कः पक्षः अस्माभिः आश्रयणीयः आदौ इति चेत् बहिरङ्गयोगपक्षः कश्चन वर्तते. यमादारभ्य अष्टाङ्गयोगे यमादारभ्य प्रत्याहारान्तः बहिरङ्गयोगः तत्र उक्तः वर्तते. तत्र साधकेन नितान्तमेव शब्दब्रह्मणः यदि परिचयः प्राप्तव्यः तर्हि पञ्चविधः यः यमः, पञ्चविधः यः नियमः, ततः अग्रे आसनादिक्रमः प्राणायामादिक्रमः यः उक्तः अस्ति सः यथावत् प्रापणीयः प्राप्तव्यः एव वर्तते. ततः परं सः या कल्पना अस्माभिः कृता, नाम शास्त्रेषु यद् उक्तं यत् मूलाधारस्थः सः आन्तरः स्फोटः यः अस्ति ततः एव ऊर्ध्वं प्रति शब्दस्य ऊर्ध्वं वयं वैखरीं यावत् एकं क्रमविशेषम् आदाय तस्य स्वरूपम् अवगच्छामः. तर्हि अस्मिन्नेव अष्टाङ्गयोगे विशिष्य एकः विधिः यः वर्तते, प्राणायामाख्यः विधिः. तत्रापि प्राणायामः विभिन्नः वर्तन्ते. योगदर्शने एव चतुर्धा प्राणायामः उक्ताः वर्तन्ते. विशिष्य कपालभाति प्राणायामः यः च हठयोग प्रदीपिकायां सङ्कीर्तितः वर्तते तस्य प्राणायामस्य अनुष्ठानेन वयं सर्वादौ अनुभवं कुर्मः यत् तत् प्राणायामकरणसमये अस्माकं मूलाधारसंस्थाने एव सर्वादौ आघातः जायते. आघातः नाम तत्र स्पन्दनविशेषः जायते. तेन स्पन्दनविशेषेण यदा आन्तरिकरूपेण कम्पनविशेष वैब्रेशन् यदुच्यते नादस्य परिचयः जायते. सः साधकः कर्तुं शक्नोति यदि अभ्यासं प्रतिदिनं करोति. तन्नादस्य आगमनम् उत्पत्तिः कथं जायते, तत्र कः मार्गः वर्तते, अथवा तच्चेतनतत्त्वविशेषः कः अन्तः यः वर्तते यः मयि शब्दम् उत्पादयन् वर्तते, अथवा अस्य वैखरीरूपस्य शब्दस्य पृष्ठे यः कश्चन वर्तते सः कथम् अस्य सञ्चालनं कुर्वन् अस्ति, एतस्य अनुभवाय सः कश्चन अनिर्वचनीयः अनुभवः इव भवति. प्राणायामः नितान्तं तत्र साहाय्यम् आचरति. ततः परम् अपरः नादस्य साक्षात् अन्तःकरणे अनुभवाय अपरोपि प्राणायामः तत्र हठयोगप्रतीपिकाग्रन्थे एव उक्तः भ्रामरीप्राणायामः. तत्र नादस्य एव विशिष्टा काचित् प्रक्रिया अनुष्ठीयते, अतः नादस्य सम्यक्तया परिचयः तेनपि सम्भवति. ततश्च अपरः प्रकारः तत्र उक्तः योगदर्शने एव यत् तस्य वाचकः प्रणवः इति. नादस्य परिचयं, नादविशेषस्य परिचयम् अवाप्य पुनः तत्र दीर्घकालं यावत् परिणतिं कर्तुं प्रणवोच्चारणं नियमेन कर्तव्यम्. तस्य ब्रह्मणः अथवा ईश्वरस्य वाचकः, वाचकरूपः यः शब्दः वर्तते ओम् इति, तस्य उच्चारणं नैरन्तर्येण कर्तव्यं. तज्जपस्तदर्थभावनं, तस्य जपं कुर्वता तस्य अर्थस्य विभावनं तेन कर्तव्यं. तस्यामेव स्थितौ, तस्यामेव च कोटौ कथं सः आन्तरः स्फोटः अथवा आन्तरिकं यत् तत्त्वम् अस्ति स्थूलभूतस्य ध्वनिरूपस्य शब्दस्य उत्पादकं यद्वर्तते तद् तस्यैव अंशत्वं भजते, अद्वैतत्वं च भजते इत्यस्य विषयस्य प्रतीतिं तत्र साधकः कर्तुं शक्नोति. अयमेव च अंशः तत्र वाक्यपदीयग्रन्थे अपि उक्तः. अपि च ओमित्येकाक्षरं परब्रह्म व्याहरन् माम स्मरन् इति गीतादीनामपि ग्रन्थानां तत्र निर्देशः वर्तते. अतः इत्थं वयं यदि योगशास्त्रस्य आलम्बनं स्वीकृत्य शब्दस्य सूक्ष्मतया परिचयं यदि प्राप्नुमः, नाम योगशास्त्रस्य साहाय्यं यदि प्राप्नुमः तर्हि शब्दः कथं ब्रह्म वर्तते इति अनादिनिधनम् इति कारिकायां यथा आरम्भः क्रियते इत्यस्य विषयस्य इतोपि वयं प्रायोगिकपक्षमुखेनपि अनुभवं प्राप्तुं शक्नुमः इति कश्चन प्रयासः अत्र विहितः अस्ति सूक्ष्मेण प्रत्यपादि. महान्तः धन्यवादाः.